लवणेषु सदा सर्पैर्दधिक्षीरजलार्णवैर्विराजितेऽस्मिन् जम्बूप्लक्षशामणिकुशक्रौचशाङ्कुष्कराङ्क्यसप्तभिर्द्वेतैर्द्वेपिते महासरोवरमहाकालपञ्चाशत्कोटिविस्तीर्ण भूमण्डलमध्ये मेरो दक्षिणपार्श्वे मलयालुत्तरे कर्मभूमौ भारतहिन्दुरुशैरामृतगुरुभद्राश्मकरमन्नकमन्दहासरिक्पदाख्यैरवखण्डमण्डिते प्रत्येकं नवसहस्रयोजन विस्तृते दण्डकचम्पकविन्ध्यमिशनैमिषकदरिकमदरिकनहुषगुहदेवदारुकारण्यादि एकादशान्याय महाराष्ट्र मगध मालव नेपाल केरळ चोल गौरव सिंह द्रविड द्राविड कर्नाटक पांड्य कुरु कुरु गांधार विदर्भ विदेह वाक्यिक पर्वत एक एकोत्तर कुंदर लंकर कुंकर मगध मद्र गुर्जरेवदानां धनुर्वार सिंधु मध्याग्नेक देशभाष भूमिवारं चित्रिते साम्य वन्दे गंगा गोदावरी तुंगभद्रा कृष्णेने कावेरी पंबा यमुना रेणुका कुद्वती मंजुला महानदी अयोध्या मधुरामाय काशी रामेश्वराय महामुखे स्थलयुते श्रीशैलस्य वायुव्यप्रदेशे देवतिर्ये मनुष्यसकार्चिकसृष्टुः परार्धद्वैजीविनो ब्रह्मणः प्रथमपदार्थे 50 द्वितीये यामे तृतीये मुहूर्ते त्रयोदशघटिकायां द्विचत्वारिंशद्विघटिकासु पात्रकल्प कूर्मकल्प ब्रह्मकल्प वराहकल्प श्वेतवराहकल्प प्रलयकल्प सहस्रकल्पानां श्वेतवराहकल्पे स्वायम्भुवस्मारोजुषोत्तमतामसनैव चाक्षुरवैवस्वत सूर्याग्नि ब्रह्म रुद्र दक्ष रौक्ष्य भौक्ष्य चतुर्दशमन्वन्तराणां सप्तमे वैवस्वतमन्वन्तरे इदानीम् अष्टाविंश महायुगे विष्णुविक्रमार्कशालिवाहनविजयाभिनन्दनाकार्जुनशंशकानामध्ये तृतीये शालिवाहनशके 28,000 कृतयुगे याते अतरुण्यन् संसार चक्रे विचित्राभिः विचित्रासु योनिषु पुनः पुनः अनेकथा जनित्वा केन वा कर्म विशेषेण इदानीम् अस्मिन् वंशे जातस्य मम जन्माभ्यासात् जन्म प्रभृति एतक्षण पर्यन्तं मध्ये वर्तिनिकाले सम्भावितानां पापानां वाक्पाणि पाद पायु उपस्थान त्वक् चक्षुः श्रोत्र जिह्वा आघ्राण एतेषाम् अन्तः करणस्य गोचरस्य संबन्धे सति सकल पाप निवृत्ति द्वारा ऋण शाश्वत सिद्ध्यर्थं मया सह दश पूर्वेश दश अपरेश मत् वंश्य आभरणैः युतां दास्यामि विष्णवे तुभ्यं ब्रह्मलोके जिगीषया कन्ये ममाक्रतो भूयाः कन्ये मे सर्वदा। నమస్కారం చేసుకోండి। కన్యే మే సర్వతో భూయాత్ సర్వే తే సర్వతో భూయాత్ ప్రధానాం మోక్షణా ప్రయాత్ విశ్వంభర సర్వభూతా సాక్షిణ్య సర్వదేవతాయారుషే ప్రదాతిద వసిష్ఠ గోత్రోద్భవస్య నాభాగ మహారాజవర్ణోరత్రే చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। వాసిష్ఠమేత్రావరణగోణనేత్రయారుషే ప్రదాతిద వసిష్ఠ గోత్రోద్భవస్య అజ మహారాజవర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। వాసిష్ఠమైత్రావరణగోణనేత్రయారుషే ప్రదాతిద వసిష్ఠ గోత్రోద్భవస్య దశరథ మహారాజవర్మణ పుత్రాయ చతుస్సాగర పర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। వాసిష్ఠమైత్రావరణగోణనేత్రయారుషే ప్రదాతిద వసిష్ఠ గోత్రోద్భవాయ అఖిలాండకోటి బ్రహ్మాండనాయకాయ తత్వాతీతాయ సచ్చిదానందమూర్తయే సూర్యవంశవ శ్రీరామచంద్ర వర్మనే వరాయ। సీతామ్మ వారు వస్తుంది వినండి। చతుస్సాగరపర్యంతం గోబ్రాహ్మణేభ్యः శుభం భవతు। ఆంగిరస అయాస్య గౌతమత్రయార్షే ప్రవరాంధ్ర గౌతమ సగోత్రోద్భవస్య స్వర్ణరోమ మహారాజవర్మణోరత్రే। चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। आङ्गिरसयास्य गौतमत्रयांशे प्रवरावित गौतमस गोत्रोद्भवस्य रस्मरोम महाराजवरुण पौत्री चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। आङ्गिरसयास्य गौतमत्रयांशे प्रवरावित गौतमस्य गोत्रोद्भवस्य क्षीरध्वज जनक महाराजवरुण पुत्री चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः गोवानुर्हिण्यरेतादिवाकर हरितस्व सहस्राचि सप्त सप्तिर्मरीचिमान् धूमत्रासम्भोत्तिष्ठामाटण्डगौतमान् हिरण्यगरवासुधरस्तप्नो हस्करोरवि अग्निगर्भोदिते पुत्रा गङ्गा सुदृणातनः। तदेव लग्नं सुदिनं तदेव दारावरं चन्द्रवरं तदेव विद्यावरं देववरं तदेव लक्ष्मी कला सुन्दरि कोमलाङ्गी श्री विष्णुपत्नी भुवनैकमाता वधूवराभ्यां वरदा भवन्तु। सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना लक्ष्मीनारायण चिन्तन सावधाना जानक्या कमलामलाञ्जलि पुरेया पद्मरागायिता न्यस्ताराघवमस्तके कपिलसत्पुत्रप्रसूनायिका स्रष्टाः श्यामलकायका गलिताया इन्द्रनीलायिता मुक्तास्ता शुभदा भवन्तु भवता श्रीरामवैवाहिकाः। श्रीभद्राचलदिव्यभव्यशिखर प्रोत्तुङ्ग सौधान्तरे नित्यश्रीमति सुन्दरे महिमये सिंहासने भासुरे स्वासे पूर्णशाश्वत सुखौ కుర్యాదిమోదం పతి. స్వామివారికి జీలకర్ర బెల్లం పెట్టిన నమస్కారం చేసుకోండి. సీతారామ